हरिः ॐ ब्रह्मजज्ञानां प्रथमं पुरस्ताद्विसेमतः सुरुचोऽव्येन आवाह सबुद्ध्या उपमा अस्यभिष्ठाः सतश्च जोनिम सतश्च विवाह जत्ते पवित्रमरचक्षगणेभ्येतमन्तरा ब्रह्म तेन पुनातु मा गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चन्दनम् त्वाङ्गन्धर्वा अखनौ स्वामिन्द्रस्त्वां बृहस्पतिः त्वामुखधे सोमो राजा विद्मान्यष्मादमुच्यत चन्दनम् अर्पयामि अक्षण्णमे मदन्तैषवप्रिया अधोखत अस्तोखत स्वभानवो विप्रानविष्टयामते जो जान्वेन्द्रते हरे चन्दनस्योपरि अक्षताम् अर्पयामि अहेरेव भोगैः प्रजेति बाहुञ्जाया हेतिम्बरे बाधमानः हस्तगनो विश्वाभ्ययूनान् विद्वान् भूमां भूमाग्सम्परिपा तुद्विश्वतः सौभाग्यद्रव्यम् अर्पयामि जहा फलिनीर्जा अफला अभुकपाजाश्च भुक्विनीः बृहस्पति प्रसूतास्तानो मुञ्चन्वग्गो हसः ऋतुकालोद्भव प्राप्त पुष्पम् अर्पयामि सायंकाले नैवेद्यं निवेदयामि।